त्वमेव केवलं हर्तसि त्वमेव सर्वं खल्विदं ब्रह्मसि त्वं साक्षादात्मसि नित्यं ऋतं वाचमि सत्यं वाचमि अवत्वं माम् अववक्तारम् अवस्तोतारम् अवदातारम् अवधातारम् अवानुचानमावशिष्यम् अवपुरस्तात् अवदक्षिणत्तात् अवपाश्चात्तात् अवोत्तरत्तात् अवच्चोर्ध्वत्तात् अवद्धरत्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मायस्त्वं चिन्माय त्वम् आनन्दमस्त्यत्वं ब्रह्ममाय त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमायो विज्ञानमायोऽसि सर्वं जगदिदां त्वत्तो जायते सर्वं जगदिदां त्वत्तस्थिस्तते सर्वं जगदिदां त्वायि लायमिष्यति सर्वं जगदिदां त्वायि प्रत्येति त्वं भूमिरपो नलो नीलो नाभः त्वं चत्वरि वाक्परिमितिपादनि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमस्त्वं ब्रह्मा भूर्भुवस्सुवरोम् गणादीं पूर्वमुच्चाराय वर्णादीं तदनन्तरम् अनुस्वरः परतरः अर्धेन्दुलासितां तारेण वृद्धाम् एतत् तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यरूपम् अनस्वरश्चन्तयरूपम् बिन्दुरुत्तरारूपम् नादसंधानम् संहितासन्धिः सैष गणेश विद्या गणकारिषिः नीचरिद्यगायत्रिक्छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तां चतुर्हस्तं पाशमान् कुशधारिणां रादं च वरदं हस्ते बिभ्राणां मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकां रक्तवाससां रक्तगन्धनुलिप्तङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनां देवां जगत्कारणाम् अच्युतम् आविर्भूतं च सृष्टियदौ प्रकृतेः पुरुषत्परम् एवं ध्यायाति यो नित्यां सा योगी योगिनां वरः। नमो व्रतपतये नमो गणपतये नमो प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदामूर्तये नमः। एतदथर्वशीर्षं योधिते सा ब्रह्मभूयाय कल्पते सा सर्वविघ्नैर्न बाधयते सा सर्वत्र सुखमेधते सा पञ्चमहापापात् प्रमुच्यते सायमधीयनो दिवसकृतं पापं नाशायति प्रातरधीयनो रात्रिकृतं पापं नाशायति सायं प्रातः प्रायुञ्जानो पापो भवति सर्वत्र धियानो पाविघ्नो भवति धर्म अर्थ काम मोक्षं च विन्दति इदम् अथर्वशीर्षमा शिष्यस्य नादेयं यो यदि मोहाद् दस्यति सा पापियान् भवति सहस्रवर्तन् अद्यं कं काममधीते तं तमनेन साधयेत् अनेन गणपतिमा विषिञ्चति सा वग्मी भवति चतुर्थ्यमनस्नान् जपति सा विद्यावान् भवति इति अथर्वनायकं ब्रह्माद्यावरणं विद्यान्न बिभेति कदचन्नेति यो दुर्वान् कौरिर्यजाति सा वैश्रवाणुपमो भवति यो यजिर्यजति सा यशोवन् भवति सा मेधवान् भवति यो मोदक सहस्रेण यजति सा वञ्चित फलमवाप्नोति या संजय समिदभिर्य जातिना सर्वं लभते सर्वं लभते अस्तौ ब्रह्मणां सम्यक् ग्रहायित्वा सूर्यवर्चस्वी भवति
सूर्यग्रहे महानद्यां प्रतिमा सन्निधौ वा सिद्धा मन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यावायत प्रमुच्यते सा सर्वविद भवति या एवं वेदः इति उपनिषद। ओम शांति शांति शांति। ओम गम गणपतये नमः।